श्रीलक्ष्मी नृसिंहकरावलम्बस्तोत्रम्। श्रीमत्पयोनिधिनिकेतनचक्रपाणे भोगीन्द्रभोगमणिराजितपुण्यमूर्ते योगीश शाश्वतशरण्यभवाब्धिपोत लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्ररुद्रमरुदर्ककिरीटकोटि सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुचसरोरुहराजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारदावदहनाकरभीकरोरु ज्वालावलीभिरतिदग्धतनूरुहस्य त्वत्पादपद्मसरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थबडिशाग्रझषोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमतिघोरमगाधमूलं सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देव कृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारभीकरकरीन्द्रकराभिघात निष्पीड्यमानववपुषः सकलार्तिनाश प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसर्पविषदग्धमहोग्रतीव्र दंष्ट्राग्रकोटिपरिदष्टविनष्टमूर्तेः नागारिवाहनसुदाब्धिनिवासशौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारवृक्षमघबीजमनन्तकर्म शाखायुतं करणपत्रमनङ्गपुष्पम् आरुह्य दुःखफलितं पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसागरविशालकरालकाल नक्रग्रहग्रसितनिग्रहविग्रहस्य व्यग्रस्य रागनिचयोर्मिनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसागरनिमज्जनमुह्यमानं दीनं विलोकय विभो करुणानिधे मां प्रह्लादखेदपरिहारपरावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारघोरगहने चरतो मुरारे मारुग्रभीकरमृगप्रचुरार्दितस्य आर्तस्य मत्सरनिदाघसुदुःखितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। वध्वा गलेयमभटा बहुतर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतं माम् एकाकिनं परवशं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्यकेशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्ख मन्येन सिन्धुतनयामवलम्ब्य तिष्ठन्। वामेतरेण वरदाभयपद्मचिह्नं लक्ष्मीनृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः। मोहान्धकारकुहरे विनिपातितस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। प्रह्लादनारदपराशरपुण्डरीक व्यासादिभागवतपुङ्गवहृन्निवास। भक्तानुरक्तपरिपालनपारिजात लक्ष्मीनृसिंह मम देहि करावलम्बम्। लक्ष्मीनृसिंहचरणाब्जमधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण। ये तत्पठन्ति मनुजा हरिभक्तियुक्ता ते यान्ति तत्पदसरोजमखण्डरूपम्। संसारयोगसकलेप्सितनित्यकर्म सम्प्राप्य दुःखसकलेन्द्रियमृत्युनाश। सङ्कल्पसिन्धुतनया कुचकुङ्कुमाङ्क लक्ष्मीनृसिंह मम देहि करावलम्बम्। आद्यन्तशून्यमजमव्ययमप्रमेयम् आदित्यरुद्रनिगमादिनुतप्रभावम्। अम्भोधिजास्य मधुलोलुपमत्तभृङ्ग लक्ष्मीनृसिंह मम देहि करावलम्बम्। वाराह राम नरसिंह रमादिकान्ता क्रीडाविलोलविधिशूलिसुरप्रवन्द्य। हंसात्मकं परमहंसविहारलीलं लक्ष्मीनृसिंह मम देहि करावलम्बम्। माता नृसिंहश्च पिता नृसिंहः भ्राता नृसिंहश्च सखा नृसिंहः। विद्या नृसिंहोऽत्र नृसिंहः लक्ष्मीनृसिंह मम देहि करावलम्बम्। प्रह्लादमानससरोजविहारभृङ्ग गङ्गातरङ्गधवलाङ्गरमास्थिताङ्क। शृङ्गारसुन्दरकिरीटलसद्वराङ्ग लक्ष्मीनृसिंह मम देहि करावलम्बम्। श्रीशङ्कराचार्यरचितं सततं मनुष्यः स्तोत्रं पठेदिह तु सत्त्वगुणप्रसन्नं। सद्यो विमुक्तकलुषो मुनिवर्यगण्यो लक्ष्मीपदमुपैति स निर्मलात्मा। यन्माययोर्जितः वपुः प्रचुरप्रवाह मग्नार्थमत्र निवहोरुकरावलम्बम्। लक्ष्मीनृसिंहचरणाब्जमधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण। श्रीमन्नृसिंहविभवे गरुणध्वजाय तापत्रयोपशमनाय भवौषधाय। तृष्णादिवृश्चिकजलाग्निभुजङ्गरोग क्लेशापहाय हरये गुरवे नमस्ते। एतत् श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रम्।